सायव देवता इति तत्र वायो अधिष्ठान देवता भवति। वायो अधिष्ठान देवता, वायु देवता इति ज्ञातुं न शक्यते, किन्तु यद् वायु प्रवहति बहिः प्रवहति तत्र वायौ अधिष्ठिता देवता वर्तते। तदेव वायोः तत्रैव वायुः शक्तिमान् स्यात्, शक्तियुक्तः प्रवहति इति। अतः तत्तद्देवता वायौ देवता। चक्षुषः सूर्यः देवता, चक्षुषः देवता सूर्यः प्रकाशसम्बन्धेन, अतः सूर्य नमस्कारादिना अर्पणादिना अर्घ्यादिना च सूर्यदेवता तृप्यति। सूर्यदेवतायां तृप्तायां तृप्यन्त्यां चक्षुषी शक्तिर्जायते। अतएव चक्षुषः सम्बन्धः सूर्येण भवति अधिष्ठानदेवता। रसनायाः वरुणः अधिष्ठानदेवता, वरुणः जलदेवता, जलेन रसनायाः सम्बन्धः तत्र तत्तदिन्द्रियाणां तत्तद्देवतासम्बन्धः शास्त्रेषु प्रसिद्धः। तदेव वरुणः देवता रसनायाः। घ्राणस्य देवता अश्विनौ इति ज्ञानेन्द्रियदेवता। घ्राणस्य देवता अश्विनौ, अश्विनौ इति कुमारौ भवतः, अश्विनीकुमारौ देववैद्यौ, एतौ देववैद्यौ प्रसिद्धौ देववैद्यौ अश्विनीकुमारौ, तौ एव देवता अत्र घ्राणस्य भवति इति ज्ञानेन्द्रियदेवताः। अत एतत् सर्वं पृथक् लिखित्वा स्मरणीयम्, एकैकस्य इन्द्रियस्य का देवता इति। श्रोत्रस्य विषयः शब्दग्रहणम्, श्रोत्रस्य विषयः स्वीयः विषयः शब्दग्रहणमेव भवति। शब्दग्रहणमात्रं श्रोत्रस्य कार्यं भवति, अन्यत् किमपि श्रोत्रं न करोति। स्पर्शनं वा रसग्रहणं वा घ्राण गन्धग्रहणं वा श्रोत्रेन्द्रियं न करोति, केवलं शब्दग्रहणं। शब्दः एव विषयः श्रोत्रस्य, तदेव ग्रहणं। त्वचः विषयः स्पर्शग्रहणं, तथैव त्वचः त्वक् इन्द्रियं, त्वगिन्द्रियं केवलस्पर्शस्य ग्रहणं करोति। एकैक इन्द्रियस्य एकैकं कार्यम्, एकैकः विषयः। चक्षुषः विषयग्रहणं, रूपः, रूप एव विषयः चक्षुषस्य, चक्षुषा विषयरूपेण रूपमेव तिष्ठति। रसनाया विषयः रसग्रहणं, घ्राणस्य विषयः गन्धग्रहणमिति। एतत् सर्वं वयं जानीमः। अत्र देवतायाः अनुग्रहेणैव तत्तद् ग्रहणं सम्भवति। यदि पूर्वतनं कर्मं न भवति, तत्तद् देवता अनुग्रहं न भवति चेत् अस्मिन् जन्मनि तदिन्द्रियं न प्रवर्तते। यदि चक्षुषी सूर्यदेवताय अनुग्रहः नास्ति, तथा चक्षुर्न प्रवर्तेत, तदा अन्धः भवेत्, जन्मना एव अन्धः जायेत। अत एव तत्तदिन्द्रियाणां देवताः सन्ति इति ज्ञातव्यं, तदपि कर्म अनुसारेणैव भवति। अतः केषाञ्चित् कर्म तथा भवति चेत् एवं दोषः उत्पद्यते। यदि अस्मिन् जन्मनि सर्वं सम्यक् कुर्मः, सत्कर्म कुर्मः, शास्त्रानुसृतं जीवनं भवति चेत् अग्रिमजन्मापि तथैव भवति। तस्मिन् जन्मनि अपि सर्वं सम्यक् प्राप्तुं शक्यते, रोगाः अपि न भवन्ति। रोगाः यदि भवन्ति चेत् रोगाः अपि कर्मानुसारेण भवन्ति। तदपि एकैक शरीर अवयवस्य देवताः सन्ति। यदा चक्षुरादिन्द्रियाणां भवति, तदेव शरीर अवयवानाम् अन्येषाम् अवयवानामपि भवति। पञ्चज्ञानेन्द्रियाणां पञ्चकर्मेन्द्रियाणां तु अत्रैव उक्ताः देवताः, किन्तु अन्येषामपि शरीरावयवानां देवता अधिष्ठानदेवताः शक्तिरूपेण सन्ति इति
तेषामपि स्मरणं पूजनं आदरश्च कर्तव्यः इति तेन तत्तदिन्द्रियाणां पुष्टिर्भवति अतएव पूर्वकृतकर्मसञ्चयः अस्ति इति मन्तव्यं भवति स कर्म अनुसारेण जन्म भवति तदा जन्म जन्मकर्मणोः सम्बन्धः प्रसिद्धः एवमेव कर्मेन्द्रियाणामपि वाक्पाणिपादपायूपस्थानीति पञ्चकर्मेन्द्रियाणि वाजो देवता वह्निः हस्तयोरिन्द्रः पादयोर्विष्णुः पायोर्मृत्युः उपस्थस्य प्रजापतिः इति कर्मेन्द्रियदेवताः वाजो विषयः भाषणम् पाण्योर्विषयः वस्तुग्रहणम् पादयोर्विषयः गमनम् पायोर्विषयः मलत्यागः उपस्थस्य विषयः आनन्द इति वाक् पाणि पाद पायु उपस्थानी पंच कर्मेन्द्रियाणि वाचः देवता वह्निः वाक् प्रथमं कर्मेन्द्रियं वाक् वाक् अस्ति वाचः देवता वह्निः वाचः देवता भवति अग्निः यदा वदामः अग्निदेवता अनुग्रहेण वदामः अत एव वाचः देवता अग्निरिति सम्बन्धः सर्वत्र शास्त्रेषु वेदे अपि सर्वत्र प्रसिद्धः वाचो देवता अग्निः हस्तयोरिन्द्रः हस्तयोरिन्द्रः अनन्तरं कुत्रापि अन्यत्र पुराणेषु अन्यत्रापि वाचो देवता वाचः पुष्टिकरी सरस्वतीदेवता इत्यपि प्रसिद्धिरस्ति सरस्वतीसूक्तं मेधासूक्तम् इत्यादिकमपि अस्ति तत्र वाचो देवता इति अत्र आधिदैविकरूपेण देवता सङ्कल्पिता कल्पिता किन्तु तस्य पुष्टिकरी विशेषपुष्टिकरी अक्षरादीनां वाचः अक्षरशास्त्रस्य तद् पुष्टिकरी भवति सरस्वतीदेवता तु वागिन्द्रियस्य वागिन्द्रियं तु अग्निदेवतया सम्बद्धः तदेव अग्निदेवता भवति इत्र तस्य पुष्टिपोषणादिकं सरस्वतीदेवी उपासनया भवति अतः अक्षराणां देवता सरस्वती भवति विद्यायाः देवता विद्याप्राप्त्यर्थं सरस्वती उपासनम् अग्नि उपासनेन विद्याप्राप्तिर्न भवति वाचः पुष्टिर्भवति तदर्थं घृतादिपानं सम्यक् क्रियते चेत् घृतपानं कृत्वा वाचः पुष्टिर्भवति इति प्रसिद्धमस्ति घृतपानं क्रियते चेत् तद् गोघृतमेव पातव्यम् अन्यत् सम्यक् न भवति अतः गोघृतं पीयते चेत् वाचः पुष्टिर्भवति वागिन्द्रियस्य अनन्तरं विद्याप्राप्त्यर्थं तद् उपासनापि सरस्वती उपासनापि कर्तुं शक्यते हस्तयोरिन्द्रः हस्तयोर्द्वयोरिन्द्रः देवता हस्तयोर् बलदेवता इन्द्रः बलस्य देवता इन्द्रः बले इन्द्र इन्द्रो मे बले तिष्ठे हस्तयोरिन्द्रः तिष्ठे पादयोर्विष्णुः पादयोर्विष्णुर्देवता भगवान् विष्णुः पादयोर्देवता भवति प्रतिष्ठा पादे पादाभ्यामेव प्रतिष्ठा भवति पदाभ्यां चलामः पदाभ्यां तिष्ठामः एवं पादयोर् प्रतिष्ठा भवति तत्र स्थितिः तु पादयोः एव कार्यं भवति पादयोर्देवता विष्णुः स्थितिकारणत्वात्
विष्णुर्देवता स्थिति कारण भवति देव अस्माकं स्थिति स्थिति कारणमपि पादौ एव भवतः अतः पादयोर देवता विष्णुरिति पायोर देवता मृत्युः पायुः प्रायण पायु शब्देन गुदेन्द्रियमेव गृह्यते किन्तु सांख्य शास्त्रेषु पायुरिति यत्र यत्र विसर्जनं भवति मलत्यागः भवति तत्र तत्र पायुरिन्द्रियमस्ति इति गृहीतं गुदेन गुदेन्द्रियेणापि मलत्यागः प्रधानतया तत्र भवति भक्षित भक्षणस्य यत् रिक्त अंशः अवशिष्टांशस्य त्यागः तेन भवति किन्तु न तावत् तेनैव यदा अस्माकं रोमकूपेषु कति रोमकूपाः सन्ति यस्तने उक्तं हा तद् संस्कृतेन वदन्तु कथं वक्तुम् सार्ध त्रिकोट्यः तद् तेषु अपि मलत्यागः भवति रोमकूपे कूपेभ्यः मलत्यागः श्वेतस्य मलत्यागः भवति श्वेतमलत्यागः भवति अन्यत् मलत्यागः अपि भवति स्नानकाले वयं फेनिलादिकं प्रयुज्य स्नानं कुर्मः तो फेनिलस्य उपयोगः तदेव भवति तत्र मलत्यागः अस्ति इति अतः रोमकूपेषु अपि पायु इन्द्रियमस्ति इति साङ्ख्यैर्विशेषैः चिन्तितं सामान्येन तु कुत्र स्थीक्रियते किन्तु तथैव एवमेव कर्णाभ्यामपि तत्रापि मलत्यागः भवति नासिकयोरपि मलत्यागः भवति एवं चक्षुषोरपि मलत्यागः भवति एवमेव यत्र यत्र मलत्यागः तत्र तत्र पायुरिन्द्रियमस्ति इति अन्यथा केवलं गुदेन भवति चेत् अन्यत्र केन इन्द्रियेण त्यागः भवति इति वक्तव्यं भवति तदेव अत्र सामान्येन पायुरिन्द्रियस्य व्याप्तिर्स्वीकृता एवं पायोर्मृत्युः मृत्युर्देवता पायोरिन्द्रिये मृत्युर्देवता तिष्ठति इति उपस्थस्य प्रजापतिः उपस्थः इति जननेन्द्रियमस्ति तत्र मूत्रत्यागादिकं भवति तत्रैव तदपि इदानीं जननेन्द्रियेण मूत्रत्यागः पुरुषाणां भवति तद् तत्र पायुरिन्द्रियमेव स्वीकर्तव्यं यद्यपि उपस्थेन भवति तथापि तत्र इन्द्रियप्रवृत्तिस्तु पायोरिन्द्रियस्यैव मलत्यागः भवति इति कुत इत्युक्ते उपस्थस्य विषयः अन्यः जननक्रिया सन्तानोत्पत्तिः उपस्थस्य विषयः सम्भोगः विषयः अत एव अस्य विसर्जनं विषयः नास्ति तो विसर्जनविषयं तु केवल विषयस्तु पायोरेव अस्ति इति कृत्वा यत्र यत्र विसर्जनं भवति मलानां त्यागः तत्र तत्र पायुरिन्द्रियस्य अस्तित्वं स्वीकर्तव्यमिति विस्तरतया ते चिन्तयन्ति तत् सम्यक् भाति अन्यथा तद् युक्तियुक्तं न विषयः अन्यः इदानीं मूत्रत्यागः जननेन्द्रियेण भवति तदपि त्यागमलत्याग एव किन्तु तत्र उपस्थस्य कार्यं न तत्र मूत्रत्यागेन आनन्दः अनुभवति इति विषयः न केवलं सम्भोग एव उपस्थस्य जननेन्द्रियस्य विषयः उपस्थस्य विषयः प्रजापतिः तदेव अत्र प्रजापतिः देवता प्रजापत्या एव सर्वं जननीयं जन्मनः प्रजापतिः सृष्टिकर्ता भवति अदेव सृष्टिकर्तृत्वेन प्रजापतिः तत्र स्थित्वा सृष्टिकर्म करोति इति उपस्थस्य प्रजापतिः इति कर्मेन्द्रियदेवताः पञ्चकर्मेन्द्रियदेवता इति पाठः अस्ति चेत् तदपि सम्यक् कर्मेन्द्रियदेवताः पञ्चकर्मेन्द्रियदेवताः एताः भवन्ति एतेषां प्रणामः भवतु अनुष्ठानं भवतु तेषां पूजनादिकं भवतु देवतानां वाचः विषयः भाषणं वाचः विषयः भाषणं भवति येन यया भाष्यते सा वाक् इदानीं चर्वणादिकं करोति तदन्यत् अतः वाचः विषयः भाषणमेव वाचः विषयः वाक् तु कर्मेन्द्रियमस्ति वाचविषयः
तत्र रसना ज्ञानेन्द्रिय वर्तते। रसना तो चर्वणादिकं करोति, स्वादु स्वीकरोति, स्वादु आस्वादनं करोति, तत आस्वाद रसास्वादनं तु रसनया भवति। यद्यपि रसनेन्द्रियोपि तत्र मुखे एव वर्तते, मुखः अन्तः जिह्वायाः पार्श्वयोः अथवा जिह्वाग्रे रसनेन्द्रियस्य स्थानं, जिह्वायाः अग्रभागे तत्रैव रसनेन्द्रिय भवति। किन्तु वाचः स्थानं तु कण्ठः, प्रथमतया कण्ठस्थानम् इत्युक्तं, तत्रैव वाणी तिष्ठति। अनन्तरं पञ्चसु अवयवेषु कण्ठादिस्थानेषु यदा व्याकरणे वयं अध्ययनं कुर्मः तथैव तत्रैव वाचः विषयः अस्ति। तद् भाषणमेव विषयः, वाचः स्थानं तत्र भवति। पाण्योर्विषयः वस्तुग्रहणं, वस्तुग्रहणं पाण्योर्विषयः, पाणिना वस्तुग्रहणं भवति, ग्रहणं सर्वत्र ग्रहणं पाणिना भवति। ग्रहणम् इत्युक्ते यत्र यत्र ग्रहणं भवति तत्रापि एवं स्वीकर्तुं शक्यते। कदाचित् पदाभ्यामपि ग्रहणं भवति चेत् तत्रापि पाण्योर्कार्यं भवति इति। पाण्योर्विषयः वस्तुग्रहणं, पादयोर्विषयः गमनं, चलनमेव पादयोर्विषयः। यदि पाणिभ्यामपि चलति तत्रापि गमनः विषयः भवति इति कृत्वा पादकार्यं भवति। कदाचित् पाण्यापि चलति चेत् तदपि गमनकार्यमेव, अतः पाण्योः पादयोश्च गमनकार्यं दृश्यते। एवं ग्रहणकार्यं च कदाचित् सामान्येन पाणिभ्यां भवति, किन्तु कदाचित् पदाभ्यामपि भवति, कदाचित् मुखेनापि भवति। मुखेनापि दन्तैरपि ग्रहीतुं शक्यते, अतः किञ्चित् ग्रहीतुम् इच्छति चेत् दन्तेनापि ग्रहीतुं शक्यते, तदपि अस्ति। अतः ग्रहणं भवति चेत् अत्रापि पाण्यविषयः भवति इति। पायोर्विषयः मलत्यागः, एवं पायु इन्द्रियस्य विषयः मलत्यागः, तद् मया इदानीं व्याख्यातं। पायोरिन्द्रियः मलत्यागः इति, पायुरिन्द्रियः न केवलं गुदस्थाने पृष्ठभागे, किन्तु सर्वत्रैव यत्र यत्र मलत्यागः तत्र तत्र ये पायुरिन्द्रियस्य सत्त्वम् अङ्गीकार्यम् इति विचारः साङ्ख्यदर्शने प्रवर्तितः। उपस्थस्य विषयः आनन्तः इति, उपस्थस्य विषयः तदेव आनन्तः। उपस्थः इति जननेन्द्रियस्य नाम भवति, आनन्तः तत्र विषयः। संभोगकाले य आनन्तः मुख्यतः अनुभवते इति अनुभवति इति कृत्वा तत्र आनन्तः विषयः इत्युक्तः। तत्र अन्येषु इन्द्रियेषु तादृश आनन्तः न लभ्यते, अतः आनन्दस्य अनुभवः इन्द्रियेण आनन्दस्य अनुभवः संभोगकाले स्पष्टतया लभ्यते इति कृत्वा तत्र उपस्थस्य सम्बन्धः कृतः। तु उपस्थस्य विषयः आनन्दः इति। एवं पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि तेषां देवताः तेषां विषयाश्च उक्ताः। एतावत्पर्यन्तं सूक्ष्मशरीरस्य अवयवाः ये सन्ति तेषां विषये उक्तम्। अनन्तरं पञ्चप्राणादया मनश्च बुद्धिश्च एका इत्यादिकमस्ति, तदग्रे चिन्त्यते तद्विषये। ॐ वासुदेवेन्द्रयोगीन्द्रं नत्वा ज्ञानप्रदं गुरुं मुमुक्षूणां हितार्थाय तत्त्वबोधोऽभिधीयते। ॐ शान्ति शान्ति शान्तिः।